इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्याः वार्ताः। भारतेन स्थापितं तन्त्रं कायाकल्पं कृत्वा चीनदेशेन सह सीमानिर्धारणस्य स्थायि समाधानाय बलं प्रदत्तम्। सममेव द्वयोः राष्ट्रयोः मध्ये निर्मितस्य विश्वासघातं निवारणाय आह्वानं कृतम्। भारतेन रूसदेशेन सह S-400 प्रणालीनाम् आपूर्तिः Su-30 MKI उन्नयनं समयसीमायां महत्वपूर्णसैन्य उपकरणानां क्रयणस्य च विषये चर्चा कृता अस्ति। अद्य ओडिशा राज्यस्य पुरीनगर्यां भगवतः जगन्नाथस्य विश्वप्रसिद्धा वार्षिकी रथयात्रा समारब्धा। अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्पः उक्तवान् यत् भारतेन सह अतीव महत्वपूर्णं सन्धिज्ञापनं शीघ्रमेव भविष्यति। अपि च भारतीय ऋतुविज्ञान विभागेन आगामिषु 2-3 दिवसेषु सम्पूर्णे देशे प्राविटागमनस्य अनुमानं कृतमस्ति। अथ वार्ताः विस्तरेण। भारतेन स्थापितं तन्त्रं कायाकल्पं कृत्वा चीनदेशेन सह सीमानिर्धारणस्य स्थायि समाधानाय बलं प्रदत्तम्। तथा च 2020-20तमे वर्षे सीमाविरोधस्यानन्तरं द्वयोः राष्ट्रयोः मध्ये निर्मितस्य विश्वासघातं निवारणाय आह्वानं कृतम्। नवदिल्ल्यां भारत-चीन सीमायां शान्तिं सौहार्दं च स्थापयितुं स्थायि संगतिं विस्तारस्य च संरचित मार्गचित्रेण समस्यानां समाधानस्य आवश्यकताम् अपि उक्तम्। चीनदेशे शंघाई सहयोग संघटनस्य SCO रक्षामन्त्रिणाम् उपवेशनस्यानन्तरं रक्षामन्त्री राजनाथ सिंहः चीनदेशीयेन स्वसमकक्षेण एडमिरल डोंग जून इत्यनेन सह द्विपक्षीयोपवेशनं कृतम्। श्रीसिंहः द्विपक्षीयसम्बन्धेषु सामान्यतया पुनः आनेतुम् उभयपक्षाभ्यां क्रियमाणं कार्यं स्वीकृतवान्। रक्षामन्त्री स्वसमकक्षं सद्यः एव पहलगामे आतङ्क्याक्रमणस्य विषये पाकिस्ताने आतङ्कवादीनां स्थानानां विध्वंसनमुद्दिश्य भारतस्य सिन्दूराभियानस्य विषये न उक्तवान्। भारतेन रूसदेशेन सह S-400 प्रणालीनाम् आपूर्तिः Su-30 MKI उन्नयनं समयसीमायां महत्वपूर्णसैन्योपकरणं क्रयणस्य च विषये चर्चा कृता अस्ति। चीनदेशस्य किंगदाओ नगरे शंघाई सहयोग संघटनस्य SCO रक्षामन्त्रिणाम् उपवेशनावधौ रक्षामन्त्रिणः राजनाथ सिंहस्य रूसी समकक्षेन आन्द्रे बेलोसोवेन सह द्विपक्षीयोपवेशनम् अभवत्। मन्त्रिणो वर्तमान भूराजनीतिकस्थितयः सीमापारातङ्कवादः भारत रूस रक्षा सहयोगं च समेत्य अन्येषु विषयेषु गहनविमर्शं कृतवन्तौ। अस्मिन् उपवेशने रूसदेशस्य रक्षामन्त्री दीर्घकालिक भारत रूस सम्बन्धानां प्रकाशनं कृत्वा पहलगाम आतङ्क आक्रमणस्य विषये भारतेन सह एकतां प्रकटितवान्। विदेशमन्त्री डॉ S जयशंकरेण उक्तं यत् भारतेन चीनदेशे शंघाई सहयोग संघटनस्य रक्षामन्त्रिणाम् उपवेशनस्य संयुक्तप्रतिवेदनं न हस्ताक्षरितम्, यतो हि तत्प्रतिवेदने आतङ्कवादस्य सन्दर्भः समाविष्टः न आसीत्। नवदिल्ल्यां वार्ताहरैः सह सम्भाषणं कुर्वन् डॉ जयशंकरः प्रोक्तवान् यत् शंघाई सहयोग संघटनस्य निर्माणम् आतङ्कवादस्य उद्देश्यं कृत्वा निर्मितम्। स अवदत् यत् रक्षामन्त्री राजनाथ सिंहः स्पष्टतया उक्तवान् यत् यदि संयुक्तप्रतिवेदने आतङ्कवादस्य उल्लेखः न भविष्यति तर्हि भारतं हस्ताक्षरं नैव करिष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। ओडिशा राज्यस्य पुरीनगर्यां भगवतः जगन्नाथस्य विश्वप्रसिद्धः वार्षिकी रथयात्रा अद्य आरभते। मन्यते यत् जून-जुलाई मासयोः संजायमाने प्रसिद्धे उत्सवे भगवान् जगन्नाथः तस्य अग्रजः बलभद्रः कनिष्ठः भगिनी च देव्यः सुभद्रायाः विग्रहरथेषु आरुह्य दर्शनं प्रददति। सममेव मातृस्वसायाः गृहं गुण्डिचा मन्दिरं गन्तुं सज्जाः कुर्वन्ति। ते गुण्डिचा मन्दिरे 9 दिनानि यावत् प्रवासम् अपि कुर्वन्ति। मन्दिर प्रशासनस्यानुसारम् अस्मिन् वर्षे उत्सवे प्रायः 13 लक्षमिताः भक्ताः भागं ग्रहीष्यन्ति। अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्पः उक्तवान् यत् भारतेन सह अतीव महत्वपूर्णं सन्धिज्ञापनं शीघ्रमेव भविष्यति। राष्ट्रपतिः अवदत् यत् अमेरिका चीनदेशेन सह सन्धिं कृतवान् अस्ति। ह्यः एकस्मिन् कार्यक्रमे प्रवदन् श्रीट्रम्पः अवदत् यत्
ते चीनदेशेन सह अधुना एव सन्धिं कृतवन्तः। भारतेन सहापि शीघ्रमेव एकः बृहत् सन्धिज्ञापनं भविष्यति। अन्यै राष्ट्रैः सह सन्धयः न भविष्यन्ति इति ट्रम्पः प्रतिपादितवान्। ध्यातव्यमस्ति यत् चीनदेशेन सह कृतस्य सन्धेः विवरणं ट्रम्पेण न प्रदत्तम्। But we're having some great deals. We have one coming up, maybe with India, very big one, where we're going to open up India. In the China deal, we're starting to open up China, things that never really could have happened. And the relationship with every country has been very good. भारतीय ऋतुविज्ञान विभागेन आगामिषु 2-3 दिवसेषु सम्पूर्णे देशे प्राविटागमनस्य अनुमानं कृतमस्ति। ऋतुविज्ञान विभागेन सौराष्ट्रे कच्छनगर्योः च अत्यन्तं प्रचण्डवृष्टेः सम्भावना प्रकटिता। आकाशवाण्याः वार्ताहरैः सह परिचर्चां कुर्वन् भारतीय ऋतुविज्ञान विभागस्य वैज्ञानिकः नरेश कुमारः अवदत् यत् अद्य देशस्य पश्चिमवर्तिषु क्षेत्रेषु अतीव प्रचण्डवृष्टेः सम्भावना प्रतिपादिता। The monsoon covers entire country during next 2 to 3 days. And along with that, there is a moderate to heavy rainfall occurring over most part of north and east India. If you talk about NCR Delhi, today we are expecting there should be light rainfall. Rainfall activity should increase light to moderate from tomorrow 28th onward, and it will continue till 30th. हिमाचलप्रदेशे विगतेषु दिवसेषु सञ्जाते प्रचण्डवृष्टेः अनन्तरं राजधान्यां शिमलायाम् अपि च राज्यस्य विभिन्नेषु भागेषु सघनमेघाः आच्छादिताः आसन्। तथापि केभ्यः स्थानेभ्यः लघुवृष्टेः सूचनाः प्राप्ताः सन्ति। तत्रत्य प्रचण्डवृष्ट्या जलप्लावनकारणेन च 8 जनाः मृताः, अपि च 2 राष्ट्रियराजमार्गौ 2 जलविद्युत्प्रकल्पौ च क्षतिग्रस्तौ सञ्जातौ। हिमाचल प्रदेशस्य कांगड़ा जनपदस्य खनियारा नगरस्य मनोनी नलिकातः 5 शवः प्राप्ताः सन्ति, यत्र आकस्मिक जलप्रलयेन 8 श्रमिकाः जलव्याप्ताः आसन्। 3 जनाः अधुनापि लुप्ताः इति ज्ञापिताः सन्ति। तत्रत्य जनान् अन्वेष्टुं साहाय्योद्धाराभियानं प्रचलति एव। ऋतुविज्ञान विभागेन अद्य श्वः च वर्षायाः कृते पीतसञ्चेतनां प्रख्यापितमस्ति। मुख्यमंत्री ठाकुर सुखविन्दर सिंह सुक्खू सर्वान् उपायुक्तान् अस्मिन् ऋतौ प्रतिकूलसमयावधौ सक्रियतां सन्धारणस्य निर्देशाः प्रदत्ताः। जम्मूकश्मीरस्य उधमपुरनगरस्य एकस्मिन् वन्यक्षेत्रे अद्य प्रातः पाकिस्तानस्य जैश ए मोहम्मद इत्यस्य गुल्मस्य 3 आतङ्कवादिनः निगडितुं सुरक्षाबलानाम् अन्वेषणकार्यक्रमम् आरब्धमस्ति। यः सुरक्षाबलेन सह संघर्षे एकः आतङ्कवादी मारितः। तस्य 3 सहचराणां वसन्तगढस्य वन्यक्षेत्रे निगडनं न सञ्जातम्। तत्रत्य सुरक्षाबलैः सम्पूर्णे क्षेत्रे अन्वेषणकार्यक्रमः अद्यापि प्रचलति एव। मुख्यवार्ताः पुनरेकवारम्। भारतेन स्थापितं तन्त्रं कायाकल्पं कृत्वा चीनदेशेन सह सीमानिर्धारणस्य स्थायि समाधानाय बलं प्रदत्तम्। सममेव 2 राष्ट्रयोः मध्ये निर्मितस्य विश्वासघातं निवारणाय आह्वानम् अपि कृतम्। भारतेन रूसदेशेन सह S-400 प्रणालीनाम् आपूर्तिः SU-30 MKI उन्नयनं समयसीमायां महत्वपूर्णसैन्य उपकरणानां क्रयणस्य च विषये चर्चा कृता अस्ति। अद्य ओडिसा राज्यस्य पुरीनगर्यां भगवतः जगन्नाथस्य विश्वप्रसिद्धा वार्षिकी रथयात्रा समारब्धा। अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्पः उक्तवान् यत् भारतेन सह अतीव महत्वपूर्णं सन्धिज्ञापनं शीघ्रमेव भविष्यति। अपि च भारतीय ऋतुविज्ञान विभागेन आगामिषु 2-3 दिवसेषु सम्पूर्णे देशे प्राविटागमनस्य अनुमानं कृतम् अस्ति। इति वार्ताः।